नमस्ते स्नेहितर श्री राघवेन्द्र स्तोत्रम् श्रीपूर्णबोधगुरुतीर्थपयोक्तिरः स्पृशन्ति नीचो च पावमुनक्रगणैः समेता दुर्वाद्य च पति किलै गुरुराघवेन्द्र वाग्देवत सरिदमु विमलीकरोतु विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदात हरिपादकं च निषेवणालब्धसमस्त सम्पत् देवा स्वभावो दिवि च तृमोयमिष्टप्रदो मे सततं सबूयत् सबूयात् भव्यस्वरूपो भवदुःखतुलशङ्काग्निचर्य सुख प्रत्यर्ति विद्वद्परिज्ञेयमहाविशेषो वाग्वैकरी निर्जिता भव्यशेषः सन्तानसम्पत् विज्ञानवाग्देहसुपाठवादिन् तत्त्वा शरीरो समस्त संख्यानुत्तमपुण्यसङ्गविलसत् प्रख्यातपुण्यावः दुस्तापत्रयनाशनो श्रीराघवेन्द्रो यतिरा गुरुमे स्यात् भयापहः ज्ञानभक्तिसुपुत्रायुर्य श्रीपुण्यवर्धनः प्रतिपादिजयस्वान्तभेदचिह्नाधरो गुरुः सर्वविद्याप्रवीणो शेषः समुपेक्षितभावज अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दया दाक्षिण्यवैराग्यवाक् ौट्य मुकाहे चेन्द्रियोस्ते नाशमायान्ति राघवेन्द्रप्रसादतः ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन् नित्यमिष्टतः श्यूनसंशयः अन्तु नः कायजान् दोषाणात्मात्मीयसमुद्भवान् सर्वानपि पुमर्तांश्चतथा तु गुरुरात्मवेत् इति कालत्रय अगम्या महिमालोके राघवेन्द्रो महायशः श्रीमद्वमता दुग्धातिचन्द्रो वधु सदा नगः सर्वयात्रापला व्याप्तै यथाशक्तिप्रदक्षिणं करोमि तव सिद्धस्य वृन्दवनागतं शिरसादारयाम्यद्य सर्वती सर्वाभीष्टार्थसिद्ध्यर्थं नमस्करां करोम्यहं तव सङ्कीर्तनं वेदशास्त्रा ज्ञानसिद्धये ज्ञानसिद्धये संसारेक्षय कुले नानाविभ्रमदुर्बमेमितपय स्तोमादिपेनोत्कटे दुःखोत्कृष्टविशेषमुद्धर गुरो मग्नरूपं सदा राघवेन्द्रगुरुस्तोत्रं यः पठेद्भक्तिपूर्वकं तस्य कुष्ठादिरो स्य जपात् भवेत् य पिबे जलमेतेन तस्य कुक्षिगता दोषः सर्वे नश्यन्ति तत्क्षणात् यद् वृन्दावनामासाद्य गे च पुष्यक्रादिसमागमे यो नोत्तमामिदं स्तोत्रमष्टोत्तरशतं चपेत् भूतप्रेतपिशाचादिपीड तस्य नाजायते एतत् स्तोत्रं समुच्चार्य गुरुवृन्दावनान्ति संयोजनाज्ञानं पुत्रवे ध्रुवं परवादीजयो दिव्यज्ञानभक्त्यादिवर्धनं सर्वावीष्टार्थिः चान्यार्थकार्यविचारणा गुरुराघवेन्द्रचरणद्वन्द्व स्मरन्य पठेत् स्तोत्रम् दिव्यमिदं सदा न हि भवेत् तस्य शुभं किञ्चन किं त्विष्टार्थसमृद्धिरेव कमल श्रीमद्वीर्यप्पण्णहृदये पूजाय राघवेन्द्राय सत्यधर्मरताय च भजतां कल्पवृक्षाय नमतां कामदेनवे वे ಸಂಪೂರ್ಣ ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಅಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವಿಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲ್ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು